आज्ञा जय जगन्नाथ। हरि बोला, हरि हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला, हरि हरि बोला। त्रिनाथं जगतामधीशं चिदं स्वरूपं शरणैकनाथं श्रीनीलगोत्राधिपतिवरेण्यं सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यम्। ओम श्री परमात्मने नमः। तो पंचदशोऽध्यायः श्री पुरुषोत्तम योग श्री भगवानुवाच ऊर्ध्वमूलमधस्ताखमस्मत्थं ब्रह्मणव्ययम् तन्नांसि यस्य परिणानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा तथा पदं तत्परिमार्गितव्यं तस्मिन् तथानानि प्रकृति। हरि बोला, हरि हरि बोला, हरि हरि बोला। गृहेद्वैतानि सञ्जाते वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं मापे भुञ्जानं मा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः नवस्थितं चक्नो प्राकृतात्मानो नैयपश्यन्ति चेतसः कदादित्वं गतं तेजो जगद्भासयतेऽखिलं यच्छन्द्रामसि यच्चाग्नो तत्तेजो विद्यवामगं गामाविश्व च भूतानि धारयामि हमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां निहमास्थितः प्राणप्राणस्तमाज सर्वश्च चाहं